व्याकरणं प्रोक्तं तस्मै पाणिनिः वाक्यकारं तत्र गतदिवसे वयं कियत्पर्यन्तं दृष्टवन्तः जल्पभिक्षपुट्टलुण्ट वृङः शागन् शाकन् इति प्रत्ययं दृष्टवन्तः। जल्पाकः, भिक्षाकः, कुट्टाकः, लुण्टाकः, वराकः इति रूपाणि। वराकी इति अस्ति, शागन् प्रत्ययः षित् अस्ति, षित् अस्ति इति कृत्वा तत्र षित् गौरादिभ्यश्च इति सूत्रेण स्त्रीत्व विवक्षायां ङीष् प्रत्ययः भवति। ङीष् प्रत्ययः भवति, तेन तत्र किं रूपं भवति? वराकी इति स्त्रीलिङ्गे रूपं भवति। एवं जल्पाकी, भिक्षाकी, कुट्टाकी, लुण्डाकी, वराकी इति ङीष् प्रत्ययान् शब्दाः भवन्ति स्त्री प्रत्यये, स्त्रीलिङ्गे स्त्रीत्व विवक्षायाम् इति तावदेव तत्र वक्तव्यमस्ति। तदनन्तरं पुनः अग्रे गच्छामः। प्रजोरिनिः इति अग्रिमं सूत्रम्। प्रजोरिनिः इति सूत्रमस्ति। प्रजवी, प्रजविनौ, प्रजविनः इति उदाहरणमस्ति। प्रापूर्वक जू धातु, जू धातु सौत्र धातु अस्ति, सूत्रे धातुपाठे नास्ति। इतः पूर्वमपि आगतमासीत्, सः धातुः आगतः जू इति सौत्र धातुः सूत्रे एव अस्ति। तर्हि तत्र एवमस्ति, प्रजोः इति अस्ति पञ्चमी एकवचनं। प्रापूर्वक जू धातोः इनिः इति अस्ति। इनि प्रत्ययविधायकं सूत्रम्। इनि इति प्रत्ययः विधीयते। कस्मिन् अर्थे? यदा अधिकारः अस्ति तच्छील तद्धर्म तत्साधुकारिषु इत्यर्थेषु इति अस्ति। तत्र प्रजोः इनिः इति अस्ति। तर्हि प्रापूर्वक जू धातोः तत्र किं भवति? तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु तत्र किं भवति? तस्मात् इनि प्रत्ययः भवति इत्यर्थः। इनि इति प्रत्ययः। इनि प्रत्यये तत्र किं भवति? इन् इति अवशिष्यते। इन् इति अवशिष्यते। इनि इति इकारः लुप्तः भवति। इकारः इत्संज्ञकः तस्य लोपः भवति। इन् इति भवति। तर्हि सूत्रार्थः प्रपूर्वात् जवतेः तच्छीलादिषु कर्तृषु इनिः प्रत्ययः भवति इति सूत्रार्थः। वैयाकरणसिद्धान्तकौमुद्यां तथा नास्ति अर्थः। काशिकातः द्रष्टव्यः। प्रपूर्वात् जवतेः तच्छीलादिषु कर्तृषु, तच्छीलादिषु तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु कर्तृषु इनि प्रत्ययः भवति इति अस्ति। इनि प्रत्ययः भवति। तर्हि तत्र किं भवति? बालमनोरमायामपि एवमेवमस्ति। प्रपूर्वात् अस्मात् इनि प्रत्ययः स्यात् तच्छीलादिषु अर्थेषु इति।
नकारादिकारः उच्चारणार्थः इत्यपि उक्तम्। तर्हि कथं भवति तस्य रूपमिति पश्यामः। प्र उपसर्गपूर्वक जू धातु, प्र उपसर्गपूर्वक जू धातु अस्ति। यदा यः बहु वेगेन धावति इत्यादिषु अर्थेषु यदा भागना तादृश अर्थे जू इति तत्र अस्ति, तत्र प्रपूर्वक जू धातु, ततः इनि प्रत्ययः, तर्हि प्रा जू इन् इति भवति, प्रा जू इन् इति भवति। प्रा जू इन् इति स्थिते तत्र उकारस्य गुणः भवति, सार्वधातुकगुणः भवति। तर्हि किं भवति? प्रा जो इन् इति भवति। अवादेशः भवति चेत् प्रा जव इन् इति भवति। मिलित्वा किं भवति? प्रा जविन्, प्रजविन् इति भवति। तस्मात् सुप्रत्यये प्रजवि इति स्वादिकार्याणि भवन्ति तत्र, तर्हि प्रजवी इति रूपं भवति। एतादृशरूपाणि वयं पूर्वं दृष्टवन्तः, तेन इदानीं विवरणं न करोमि। प्रजवी इति भवति। प्रजवी, प्रजविनौ, प्रजविनः इति सिद्धरूपं भवति। प्रजवी, प्रजविनौ, प्रजविनः इति सिद्धरूपं भवति। तदनन्तरं पुनः अग्रिमं सूत्रं तावदेव तस्य अस्ति। अग्रिमं सूत्रमस्ति जी दृक्षि वि श्री इण वम अव्यथ अभ्यम परिभू प्रसूभ्यश्च इति अग्रिमं सूत्रम्। तत्र शृणुमः। इति तस्य उच्चारणमस्ति। तत्र एवमस्ति जि द्र क्षि वि श्री इण वम अव्यथ अभ्यम परिभू प्रसूभि प्रसूभ्यश्च प्र उपसर्गपूर्वक सु, प्र उपसर्गपूर्वक सु। तर्हि तत्र जि अस्ति, दृ अस्ति, क्षि अस्ति, वि अस्ति, श्री इण वम नञ्पूर्वक व्यथ अव्यथ, नञ्पूर्वक व्यथ अभिपूर्वक अम, अनन्तरं परिपूर्वक भू, प्रपूर्वक सु। एतेभ्यः धातुभ्यः इनि प्रत्ययः भवति तच्छ्वील तद्धर्म तत्साधुकारेषु अर्थेषु इत्यर्थः। सूत्रार्थः स्पष्टः। इनि प्रत्यय विधायकं सूत्रं पूर्वसूत्राद् इनि इति अनुवर्तते। इनि इति अनुवर्तते। कृततिङ् इति कृत्, अन्य सर्वं यथापूर्वं तत्र अधिकाराः भवन्ति। तर्हि जे द्र क्षि वि श्री इण वम नञ्पूर्वक व्यथ अभ्यम, अभ्यम इति अस्ति, अभिपूर्वक अम, परिपूर्वक भू, अनन्तरं प्रपूर्वक सु। एतेभ्यः धातुभ्यः इनि इति प्रत्ययः भवति इति सूत्रार्थः। तत्र पश्यतु काशिका। एवमेव सूत्रार्थः जि जये दृङ् आदरे क्षि क्षये क्षि निवासगत्योः इति द्वयोरपि ग्रहणं, प्रसु इति षु प्रेरणे इत्यस्य ग्रहणं, जि प्रभृतिभ्यः धातुभ्यः इनि प्रत्ययः भवति तच्छीलादिषु कर्तृषु इति सूत्रार्थः। जि
प्रभृतिभ्यः जि प्रभृतिभ्यः धातुभ्यः इनि प्रत्ययः भवति इति सूत्रार्थः। पश्यतु, सूत्रार्थः अत्र दत्तः अस्ति। जयी दरी क्षयी विश्रयी अत्ययी वमी अव्यधी अभ्यमी परिभवी प्रसवी इत्यादि रूपाणि भवन्ति। तस्य एतानि रूपाणि अत्र तत्र पुनः पश्यामः वयं तत्र किं किम् अस्ति इति एकैक धातुं स्वीकृत्य वयं तत्र उदाहरणानि पश्यामः। प्रथमधातुः अस्ति जि। जि जये इति धातु वयम् इतः पूर्वं दृष्टवन्तः। धातुं वयं जानीमः। कः धातुः? जि जये अभिभवे च। जि जये अभिभवे च इति एतत् वयं जानीमः, इतः पूर्वं दृष्टवन्तः। एकम् उदाहरणं विस्तरेण पश्यामः, अन्यत् सर्वं समानमस्ति। जि धातु अनेन सूत्रेण इनि प्रत्ययः। जि धातु इकारस्य लोपे इन् इति भवति, जि इन् इति भवति अनेन सूत्रेण। तर्हि तत्र इकारस्य पुनः सार्वधातुकगुणः भवति। सार्वधातुकगुणः भवति चेत् जे सार्वधातुकगुणे जे इन् इति भवति। जे इत्यस्य अयादेशः भवति चेत् ज य इति भवति। जय इन् इति भवति, मिलित्वा जयिन्। जयिन् इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये उपधादीर्घे न लोपप्राज्ञकारलोपे सुप्रत्ययस्य लोपे जयी इति रूपं भवति। जयी इति रूपं भवति। जयी इत्युक्ते यस्य जयस्वभावः अस्ति, सर्वदा सः जयति, तादृशस्वभाववान् जयी इति उच्यते। जयी जयिनौ जैनः इति सिद्धरूपम्। जयी जैनौ जैनः इति सिद्धरूपं भवति। दृङ् धातु अग्रिम दृ। दृ आदरे। कः धातुः? दृ आदरे। दृ आदरे इति अस्ति। दृङ् तुदादिगणे अस्ति। यदा आ उपसर्ग, अयं धातुः आङ् उपसर्गपूर्वकः एव प्रयुज्यते इति आद्रियते। अत्र दरी इत्यस्ति। तत्र दृङ् आदरे इति धातु। आद्रियते आद्रियेते आद्रियन्ते। आद्रियस्य आद्रियते आद्रियध्वे आद्रिय आद्रियावय आद्रियामहे इति सिद्धरूपं भवति। तर्हि तत्र दृ इति धातु इन् प्रत्ययः। दृ धातु इन् प्रत्ययः। तत्र किं भवति? तत्र भवति, तत्र इनि प्रत्यये भवति ऋकारस्य गुणः भवति। ऋकारस्य गुणः भवति सार्वधातुकगुणः। तर्हि किं भवति? दर् इति भवति, इन् भवति। तत्र मिलित्वा किं प्रातिपदिकं भवति? दरिन्। दरिन् इति प्रातिपदिकं भवति। तस्मात् सुप्रत्यये तत्र पुनः तत्र स्वादिकार्ये दरी इति रूपं भवति। दरी। दरी इत्युक्ते यस्य आदरकरणं स्वभावः अस्ति, यः आद्रियते सः आदरं करोति, सः सर्वेषां, तादृशः स्वभावः, तादृशः अस्ति दरी इति। यदा दरी इति अस्माकं हिन्दीभाषायां दरी अस्ति, सा दरी नास्ति। तत्र भिन्नः अर्थः भवति। तत्र आदरं करोति इति। क्षयी नष्टं भवति। क्षिक्षये। क्षिक्षये इति अस्ति धातु। क्षिक्षये इति धातुः अस्ति। क्षि
निवासगत्योः इति धातुः अस्ति उभयोरपि भवति धातुद्वयमस्ति अत्र उल्लेखः क्षि क्षये इत्यपि धातुः अस्ति क्षि निवासगत्योः इति तुदाति एतेभ्यः उभयतापि उभौ अपि धातु ततः किं भवति तत्र ग्रहणमस्ति क्षि धातोः क्षीयति क्षीयतः क्षीयन्ति इति अस्ति उभयोरपि ग्रहणं तत्र करणीयमस्ति तर्हि तत्र किं भवति क्षि धातु समानप्रक्रिया क्षि धातु इन् भवति गुणः भवति क्षे इन् भवति अनन्तरं किं भवति अयादेशः भवति क्षै इति भवति तत्र पुनः सुप्रत्यये स्वादिकार्ये क्षयी इति रूपं भवति निवासं करोति इति स्वभावः अस्ति गतिशीलः इति स्वभावः अस्ति अथवा नष्टं करोति इति स्वभावः अस्ति तादृशः क्षयी इति अस्ति विपूर्वक श्रिञ् धातु विपूर्वक श्रिञ् धातु विश्रयी इति उदाहरणं विश्रयी श्र कः धातुः अस्ति श्री श्रीसेवायां किं भवति श्रिञ्सेवायाम् इति धातु श्रिञ्सेवायां श्रयति श्रयतः श्रयन्ति श्रयसि श्रयथः श्रयथ श्रयामि श्रयावः श्रयामः इति उभयपदी अस्ति श्रयते श्रयेते श्रयन्ते इत्यपि रूपं भवति उभयपदी अस्ति श्रिञ् इति ञित् अस्ति खलु ञित् अस्ति चेत् उभयपदी भवति उपसर्गः अस्ति वि वि उपसर्गपूर्वक श्री धातु वि श्री इन् इति भवति तत्र वि किं भवति श्रे इन् वि श्रयिन् श्रय विश्रय इन् एवं भवति विश्रयिन् इति भवति विश्रयिन् इति प्रातिपदिकं तस्मात् सुप्रत्यये विश्रयी इति रूपं भवति विश्रयी इति प्रथम एकवचनं विश्रयी विश्रयिनौ विश्रयिनः इति सिद्धरूपं भवति विश्रयी विश्रयिनौ अर्थात् यस्य सेवाकरणं यस्य स्वभावः अस्ति सः सेवाकरणं यस्य स्वभावः अस्ति सः यथा विश्रयी इति उच्यते अत्ययी इति अग्रिमः शब्दः अत्ययी अत्ययी इत्युक्ते कः अर्थः यः अतिक्रमणं करोति तादृशस्वभाववान् अत्ययी इति तत्र किमस्ति अति उपसर्गपूर्वक इन् गतौ धातु उपसर्गपूर्वक किं भवति अति इ इन् अति इ इन् इति अस्ति तत्र इकारस्य गुणः भवति तर्हि अति अति इन् तर्हि एकारस्य अयादेशः भवति न एकारस्य अयादेशः भवति तर्हि अति अय इन् इ प्लस् आ इको यणचीति यणादेशः अत्यय अत्यय इन् इति भवति मिलित्वा अत्ययिन् इति भवति तस्मात् सुप्रत्ययः सुप्रत्यये सुप्रत्यये तस्य स्वादिकार्ये अत्ययी इति भवति
एवं भवति अत्ययी इति भवति। अग्रिममस्ति वमी इति शब्दः। वमनं करोति इति स्वभावः यस्य अस्ति सः वमी। वमनं करोति इति स्वभावः अस्ति। तर्हि तस्य किं भवति? वम धातु। टु वम उद्गिरणे। टु वम इति धातुः अस्ति। टु वम उद्गिरणे इति अस्ति। टु वम उद्गिरणे इति वमति वमतः वमन्ति वमसि वमथः वमथ वमामि वमावः वमामः इति सिद्धरूपम्। टु वम उद्गिरणे इति अस्ति। अस्तु, तर्हि तत्र वमनशीलः अत्रापि किमपि विशेषतः नास्ति। तत्र किं भवति? वम इन वम वमिन्। वम इन मिलित्वा वमिन्। वमिन् इति भवति। सुप्रत्यये प्रथम एकवचने सुप्रत्यये तत्र वमी इति भवति। वमी इति रूपं भवति। वमी। अग्रे अव्यथी इति अस्ति। नञ्पूर्वक व्यथ धातु। व्यथ व्यथि भयसञ्चलनयोः। भयचलनयोः इति धातु। व्यथि कस्मिन् अर्थे भवति? भयसञ्चलनार्थे। भयसञ्चलनयोः इति अस्ति। व्यथते नञ्पूर्वक अस्ति। न व्यथ। नकारस्य लोपः भवति। न लोपो नञः इति। तत्र किं भवति? न व्यथ व्यथ इन्। न लोपो नञः इति सूत्रेण तत्र नकारस्य लोपः भवति। तर्हि अव्यथ इन्। अव्यथ इन् मिलित्वा अव्यथिन् इति भवति। तस्मात् सुप्रत्यये स्वाधिकार्ये अव्यथि इति भवति। अव्यथि इति भवति। अव्यथि इतोपि एकमस्ति खलु? इतोपि किमस्ति तत्र? अभ्यमी अस्ति, परिभवी अस्ति, प्रसवी अस्ति। अभ्यमी कथं भवति? अभिपूर्वक अमधातु। अभिपूर्वक अमधातु। अमरोगे। अम धातु अत्र अस्ति, रोगार्थे अस्ति। यस्य अधिकं रोगः अस्ति सः अभ्यमी इति वदति। आमयति, आमयतः, आमयन्ति, आमयसि, आमयथः, आमयथ। उभयपदी अस्ति चुरादि। आमयामि, आमयावः, आमयामः इति अस्ति। आमयते, आमयेते, आमयन्ति। गत्यादिः यः वर्तते सः स्वीक्रियते, यतोहि सः अभिपूर्वकः भवति। गत्यादिः यः धातुः सः स्वीक्रियते। अभिपूर्वकः भवति सः नित्य एव। अभिपूर्वकः अम गत्यादिषु। एतद्वा? एवं न, तथा किमपि नास्ति। यतो गतिशीलः इत्यर्थे भवति। तत्र अभि भवति। अभि तथा नियमः नास्ति। तथा नियमः नास्ति। अम इत्यस्य तथा नियमः नास्ति।
एतदेव करणीयम् इति नास्ति। अमरोगे अस्ति खलु। अमरोगे इत्यपि अस्ति, अमगतिशीलेषु अस्ति, तत्रापि अस्ति। गतिशीलेषु नास्ति। पश्यामः। बालमनोरमायां वर्तते। एकं तदेव पश्यन्तु। अमुगत्यादिषु इति तत्र अस्ति अभिपूर्वः। अभिपूर्वः इति तत्र गत्यादि उभयतापि चलति भो, तत्र एवं किमपि नास्ति, गतिशीलः भवति इति तदेव। तत्र एष एव धातु भवेत् इति तत्र नास्ति, अभिपूर्वः इति अस्ति। अमुगत्यादिषु अभिपूर्वः इति अभिपूर्वः भवति चेत् सर्वदा तथा भवति इत्यर्थः नास्ति। अभिपूर्वः अमु धातु इत्यर्थे तत्र दत्तः अस्ति, तावदेव। अत्र नियमः न क्रियते, अभि अस्ति इति कृत्वा अमुगत्यादिषु इति नियमः क्रियते, तथा नास्ति, तथा नास्ति। तत् तस्य व्याख्या। अस्तु, नाम चिन्ता नास्ति, उभयतापि चलति। तर्हि अभि अम इन् अभ्यमिन् इति भवति, अभ्यमिन् इति भवति। तस्मात् सुप्रत्ययः तस्य स्वादिकार्ये अभ्यमी इति रूपं भवति। एवं परिभवी इति शब्दः अनादरं करोति इति स्वभावः यस्य अस्ति। परि पूर्वक भू सत्तायाम् इति धातु अनादरार्थे भवति। परिभवति इत्युक्ते अनादरार्थः तत्र अस्ति किञ्चित्। तर्हि तत्र किं कथं भवति? परि पूर्वक भूधातु इन्न, भूधातोः गुणे परि भो इन्न, अवादेशे परिभव इन्न परिभविन् इति रूपं भवति। परिभविन् इति प्रक्रिया सरला अस्ति इति कृत्वा अहं पुनः न लिखामि अत्र। तर्हि परिभवी परिभविनौ परिभविनः इति सिद्धरूपं भवति। परिभवी परिभविनौ परिभविनः इति सिद्धरूपं भवति तत्र। अग्रिमं किमस्ति? प्रसवी। एवं तत्र प्र उपसर्गपूर्वक षु प्रेरणे इति धातु। प्र उपसर्गपूर्वक षु प्रेरणे इति धातु। षु एवमस्ति। षु प्रेरणे इति षकारस्य सकारः भवति। तर्हि सुवति एतदितः पूर्वमपि अस्माभिः दृष्टमस्ति, तेन कारणेन तत्र प्रा प्रा सु इन् इति भवति। गुणः भवति चेत् प्रा सो इन् भवति। अवादेशः भवति चेत् प्रा स वि न इति भवति। तस्मात् सुप्रत्ययः प्रसविन् इति भवति। प्रसविन् इति तावत्पर्यन्तं तस्य उदाहरणानि। तत्र पुनः अग्रिमं सूत्रमस्ति। इदानीं वयम् अग्रे गच्छामः, तावदेव तत्र विवरणमस्ति। अग्रिमं सूत्रम् इदानीम् एतत् सूत्रं समाप्तं। तत्र परिभवी प्रसवी इति पर्यन्तम् अग्रिमं सूत्रं किमस्ति? आलुच् प्रत्यय विधायकं सूत्रम्। आलु इति अवशिष्यते। आलु इति अवशिष्यते। स्पृहि गृहि पति देहि निद्रा तन्द्रा श्रद्धाभ्य आलुच् इति अस्ति। चकारः इत् भवति, आलु इति अवशिष्येत। वयं जानीमः दयालुः, निद्रालुः, तन्द्रालुः, श्रद्धालुः इत्यादि शब्दाः सुपरिचिताः शब्दाः। परन्तु तत्र आलु अस्ति वा न वा इति इदानीं ज्ञायते। तर्हि तत्र पश्यामः के के धातवः। स्पृहि स्पृहि गृहि पथि देयि
निद्रा तंद्रा श्रद्धा येभ्यः सप्तभ्यः आलुच् स्यात् तच्छीलादिषु अर्थेषु इति सूत्रार्थः। स्पृहि गृहि पति देयि निद्रा तंद्रा श्रद्धा येभ्यः सप्तभ्यः आलुच् प्रत्ययः स्यात् तच्छीलादिषु अर्थेषु इत्यर्थः। तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु इत्याशयः। तत्रापि एवमस्ति। तत्र एतद् भवन्तः द्रष्टुं शक्नुवन्ति। स्पृहि गृहि पति दयि निद्रा तंद्रा श्रद्धाभ्य आलुच। इति आलुच् इति सूत्रं। स्पृहि गृहि पति दयि निद्रा तंद्रा श्रद्धाभ्य आलुच। तत्रापि एवमस्ति। स्पृह ईप्सायां ग्रहणे पतगतौ चुरादौ अदन्ताः पठ्यन्ते। दय दानगतिरक्षणेषु द्राकुत्सायां गतौ नी पूर्वाद् तत्पूर्वाश्च तदो नकारान्तता च निपात्यते। दुधान्य शरत्पूर्वः तत्र एतेभ्यः तच्छीलादिषु कर्तृषु आलुच् प्रत्ययः भवति। स्पृहयालुः गृहयालुः पतयालुः तत्र दयालुः निद्रालुः तन्द्रालुः श्रद्धालुः आलुजिशीनः ग्रहणं कर्तव्यम् इति शयालुः इत्यादि उदाहरणानि तत्र दत्तानि सन्ति। सरलविषयः बहु अधिकविवरणं किमपि नास्ति। तत्र पश्यामः, प्रक्रियां पश्यामः। तत्र प्रथममस्ति स्पृहयालुः इति। स्पृहयति तादृशस्वभाववान् यः इच्छति। स्पृहा यस्य स्वभावः अस्ति सः यदा इच्छति चातेः तादृशस्वभावः। स्पृह ईप्सायां तत्र स्वार्थिकनिच्छस्ति स्पृहि इति अस्ति खलु। स्वार्थिकनिच्छस्ति तर्हि स्पृहि आलुच्। स्पृहि आलुच् इति भवति। तर्हि कथं भवति? स्पृहि धातु, स्पृहि धातोः आलुच् प्रत्ययः स्पृहि आलु, चकारस्य संज्ञालोपः। स्पृ मुद्रणं कष्टं भवति। स्पृ अनन्तरं किं करणीयं भवति? रैट्। स्पृ हि इति भवति। स्पृहि धातु तस्मात् किं भवति? आलुच्। तर्हि तत्र स्पृहि आलुच् इति स्थिते तत्र किं भवति? तत्र चकारस्य संज्ञालोपः भवति। चकारस्य संज्ञालोपः भवति चेत् तत्र स्पृहि अनन्तरम् आलु इति भवति। स्पृहि आलु इति तिष्ठति। णिलोपः भवितुमर्हति तत्र नेरनिटि इति सूत्रेण। तस्य बाधा अस्ति तत्र केन सूत्रेण? अयामन्ताल्वेयेल्वि नुष्णुषु इति सूत्रमस्ति। इतः पूर्वमपि वयं तत् सूत्रं दृष्टवन्तः। भवन्तः कदाचित् स्मरन्ति, कुत्रचित् उदाहरणेषु एतत् सूत्रं वयं कृतवन्तः। किं सूत्रमस्ति? अयादेशः अयामन्ताल्वायेन त्विष्णुषु। अयामन्ताल्वायेन त्विष्णुषु इति सूत्रमस्ति। अयत् आदेशः भवति।
आम अन्त आलु आय इत्नु इष्णुषु यदा इष्णुच् प्रत्ययः कृतः तत्र इदम् उदाहरणम् इदं सूत्रम् आगतमस्ति आमन्त आलु आय इत्नु इष्णु इत्येतेषु परतः नेः अयादेशः भवति इति अस्ति। तर्हि अत्र किं भवति स्पृहि इत्यस्य इकारस्य स्थाने तत्र किं भवति अयादेशः भवति अय आदेशः भवति अय आदेशः भवति चेत् स्पृह य इति भवति स्पृह य इति भवति आलु इति भवति मिलित्वा किं भवति स्पृह या स्पृहयालु इति भवति। तस्मात् सुप्रत्ययः सुप्रत्यये तस्य ऋत्वे विसर्गे स्पृहयालुः इति रूपं भवति स्पृहयालुः इति स्पृहयालुः इति। अग्रिममस्ति गृहयालुः इति अस्ति गृहयालुः तत्रापि एवमस्ति गृहग्रहणे इति धातु गृहग्रहणे इति धातु गृहग्रहणे इति धातोः निचन्तशब्दः। तर्हि तत्र किं भवति गृहि आलु गृहि गृहि आलु इति भवति। अत्रापि एवमेव भवति इकारस्य स्थाने अनेन सूत्रेण तत्र अयामन्ताल्वायेन् विष्णुषु इति सूत्रेण अयादेशः भवति। अयादेशः भवति चेत् तत्र किं भवति गृह या इति भवति गृहयालु इति सुप्रत्ययः भवति। तर्हि गृह या लुः इति सिद्धरूपं भवति। तत्र प्रथम एकवचनं गृहयालुः गृहयालू गृहयालवः इति सिद्धरूपं भवति गृहयालु गृहयालुः गृहयालू गृहयालवः इति सिद्धरूपं। पतगतौ इति धातु पतगतौ इति धातु पतनशीलः अथवा पतनशीलः इति पतनं नास्ति चलनशीलः इत्यर्थः। तत्र पतधातु गत्यर्थः पतधातु अस्ति। तर्हि तत्र पति इति भवति पति आलु पति आलु इति भवति। अयादेशः पतयालु सुप्रत्यये विसर्गे पतयालुः इति रूपं भवति पतयालुः इति। दयालुः दयालुः इति दय धातु दय दय धातु अस्ति। दय कस्मिन् अर्थे अस्ति दय धातु दान गति रक्षण अहिंसा दानेषु इत्यादिषु अर्थेषु दयते दयेते दयन्ते आत्मनेपदी। तर्हि दयालुः इति भवति यस्य दानं गति रक्षणं यस्य स्वभावः अस्ति सः दयालुः इति उच्यते दयालुः। तर्हि दय दय इति शब्द दय इति धातु अत्र निच्च नास्ति केवलं दय इत्येव भवति। दय इति भवति आलु भवति मिलित्वा दयालु इति भवति सुप्रत्यये विसर्गे दयालुः इति भवति दयालुः। निद्रालुः नि पूर्वगद्रा कुत्सायां गतो इति धातु अस्ति द्रा धातु परन्तु उपसर्गपूर्वक द्रा धातोः निद्राति इति अर्थः भवति यस्य
शयनम सोने का स्वभाव जिनको है सह निद्रा स्वभावी इत्यर्थः। निद्रालु द्राकुत्सायां गतौ इति धातुः अस्ति। एवमस्ति। तस्मात् नि उपसर्गः भवति चेत् निद्राति इति भवति। निद्राति द्राति इति कुत्सायां गतौ, परन्तु नि उपसर्गः भवति चेत् अर्थस्य परिवर्तनं भवति। तर्हि नि द्रा इति भवति। तत्र सवर्णदीर्घः भवति। कथं भवति धातुः? द्रा इति अस्ति खलु, द्रा इति भवति, तर्हि सवर्णदीर्घः भवति। नि द्रा आलु मिलित्वा सवर्णदीर्घे निद्रालु इति भवति। सुप्रत्ययरुत्ते विसर्गे निद्रालुः इति रूपं भवति। तदनन्तरं तत्पूर्वोद्रा तदो नान्तत्वं निपात्यते। तत् उपसर्गपूर्वक द्रा धातु तत्र तन्द्रालुः इति रूपं भवति। तत्र एक नकारत्वं नकार तदो नान्तत्वं निपात्यते। तत् इत्यस्मात् तत्र दकारस्य स्थाने नकारः निपात्यते। तत्र तद् पूर्वक द्रा कुत्सायां गतौ इति। तत् उपसर्गपूर्वक किं भवति? एवं भवति। तद् इति अस्ति, द्रा इति अस्ति, आलु इति अस्ति। तर्हि अत्र किं करोति? दकारस्य स्थाने नकारः निपात्यते। तदेव उक्तं तत्पूर्वोद्रा तदो नान्तत्वं निपात्यते। नान्तत्वं निपात्यते चेत् किं भवति? ता न इति भवति। अनन्तरं द्रा इति भवति, आलु इति भवति। तर्हि मिलित्वा तन्द्रा आलु सवर्णदीर्घे तन्द्रालु इति भवति। तस्मात् सुप्रत्ययरुत्ते विसर्गे तन्द्रालुः इति रूपं भवति। तन्द्रालुः। श्रद्धालुः इति अग्रिमं। श्रद्धालुः इति अस्ति। श्रद्धपूर्वक डु धान्य धातु श्रद्धा। श्रद्धपूर्वक तत्र कथं भवति? था धातु अस्ति, डु धान्य धारणपोषणयोः इति धातु। तत्र श्रद्धपूर्वक था धातु आलुच् एवमस्ति। मिलित्वा श्रद्धा इति भवति, आलु इति भवति। मिलित्वा पुनः सवर्णदीर्घे श्रद्धालु इति भवति। तस्मात् सुप्रत्ययरुत्ते विसर्गे श्रद्धालुः इति रूपं भवति। श्रद्धालुः इति आलुच् प्रत्ययान्तः शब्दः। आलुच् प्रत्ययान्तः शब्दः तावदेव तत्र अस्ति। तदनन्तरं पुनः एकं वार्तिकमस्ति तत्र। शीङो वाच्यः इति वार्तिकं। शीङो वाच्यः। एतत् सर्वम् अभवत्। नान्तत्वं निपात्यते। तन्द्रालुः श्रद्धा। शीङो वाच्यः इति वार्तिकं। शीङधातोः अपि आलुचु वक्तव्यम् इत्यर्थः। तद्धर्म तच्छील तत्साधुकार्येषु अर्थेषु शीङधातोः किं करणीयं? शीङधातोः अपि आलुच् प्रत्ययः भवति इत्यर्थः। आलुच् प्रत्ययः भवति। शीङधातोः अपि आलुच् प्रत्ययः भवति। शीङस्वप्ने। शीङस्वप्ने इति धातु बहुवारं दृष्टम् अस्माभिः। शी धातु
आलुच् तर्हि तत्र गुणः भवति शीङोवाच्यः इति तत्र ईकारस्य गुणः भवति तर्हि शे इति भवति आलु अयादेशः शयालु इति भवति सुप्रत्ययरुत्ते विसर्गे शयालुः इति यस्य अधिकं शयनं करोति इति स्वभावः अस्ति सः शयालुः इति उच्यते यदा येषाम् अधिकं शयनस्य स्वभावः अस्ति सः शयालुः इति उच्यते शयालुः शयालु शयालवः इति सिद्धरूपं भवति एवं तर्हि अग्रिमं सूत्रम् इदानीम् एतत् समाप्तं तत्र अग्रिमं सूत्रमस्ति धाधेट् सि शद सदो रुः इति सूत्रम् रु प्रत्यय विधायकं सूत्रम् रु इति प्रत्ययः विधीयते कस्मिन् अर्थे तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु केभ्यः धातुभ्यः तत्र उक्तं दा थेट् सि शद सद् एतेभ्यः धातुभ्यः तद्धर्म तच्छील तत्साधुकारिषु अर्थेषु कः प्रत्ययः विधीयते रु रु प्रत्ययः विधीयते इति अस्ति किमस्ति सूत्रसंख्या 3139 एकक्षणम् एतदस्ति सूत्रं धाधेट्सि शत सदः रुः इति तत्र काशिकायामस्ति धा धाधेट सि शत सद इत्येतेभ्यः रु प्रत्ययः भवति इति अस्ति रु प्रत्ययः विधीयते तत्र एकैकम् उदाहरणं पश्यामः दा धातु डुदान्य दाने इति डुदान्य दाने इति धातुः अस्ति दारुः इति उदाहरणं दारुः इत्युक्ते डुदान्य दाने इति धातोः अपि रूपं भवति दो अवघण्डने इत्यस्मात् अपि भवति देङ् रक्षणे इति धातोः अपि भवति धातुत्रयमस्ति किं किमस्ति दान्यदाने दो अवघण्डने देङ् रक्षणे इति त्रिभ्यः धातुभ्यः रुप्रत्ययः भवति अनेन सूत्रेण रुप्रत्ययः भवति तर्हि दा इति भवति सर्वं कारणं दा धातु एव भवति तत्र दा इति भवति तत्र दा इति दो इति भवति चेदपि दा इत्येव भवति आदेश उपदेशे अशिति इति सूत्रेण देङ् धातु अस्ति चेदपि आ एव भवति आदेश उपदेशे अशिति तर्हि तत्र दा इत्येव भवति सर्वत्र दा धातु अस्ति चेदपि दा भवति दो अवखण्डने इति अस्ति चेदपि दा भवति देङ् रक्षणे इति धातु भवति चेदपि दा भवति आदेश उपदेशे अशिति सूत्रम् तर्हि तत्र दा धातोः कः प्रत्ययः रुप्रत्ययः तर्हि किं भवति मिलित्वा दारु इति भवति सुप्रत्ययरुक्ते विसर्गे दारुः इति सिद्धरूपम् दारुः इत्युक्ते कः अर्थः दानस्वभावी इत्यर्थः अवखण्डनस्वभावी इत्यर्थः रक्षणस्वभावी इत्यर्थः एतेषु कमपि अर्थं स्वीकर्तुं शक्नुमः यदा यः पानं करोति तादृशस्वभाववान् इत्यर्थे थारुः इति प्रयोगः धेट् पाने स्तनन्धयः इत्यादि प्रयोगः अस्ति खलु धेट् धातु धेट् पाने इति धातुः अस्ति
थेट पाने इति धातु थयति थयतः थयन्ति थयसि थयतः थयत थयामि थयावः थयामः इति अस्ति। तर्हि तत्र धे इति अस्ति। धेरु किं भवति? धे इति धातु तदनन्तरं रु। तत्र किं भवति? धे इत्यस्य आदेश उपदेशे अशिति इति सूत्रेण तत्र आकारः धा रु इति भवति। मिलित्वा धारु इति भवति। धारु इति भवति। सुप्रत्ययरुत्वे विसर्गे धारुः इति प्रथम एकवचनं। धारुः धारु धारवः इति सिद्धरूपं भवति। नेक्स्ट सेरुः। सेरुः शिन्यबन्धने इति धातु। शिन्यबन्धने शिन्यबन्धने इति सि इति भवति। शिन्यबन्धने सि इति भवति। रु भवति। तर्हि तत्र किं भवति? तत्र सार्वधातुक अर्थधातुकयोः गुणः भवति। सेरु सेरुः इति भवति। सेरुः इति भवति। यस्य बन्धनं करोति इति स्वभावः अस्ति सः। बन्धनं करोति इति यस्य स्वभावः अस्ति सः। अग्रिम उदाहरणं किमस्ति? शत्रुः। शत्रुः शादृ शातने इति धातु। किञ्चित् तिखा यः करोति तादृशं किञ्चित् कटु व्यवहारं करोति तादृशः किं वदति? तत्र शादृ इति धातु। शादृ शातने इति धातु अस्ति। शादृ शातने इति धातु। तस्मात् शीयते शीयते शीयन्ते इति सिद्धरूपं भवति। तर्हि ततः शदृ शातने इति धातोः तत्र किं भवति? शद्रु इति रूपं भवति। शद्रु इति कथं भवति? शादृ इति अस्ति। मिलित्वा शद्रु। अरे शद्रु एवं भवति खलु? रैट्। तस्मात् सुप्रत्ययरुत्वे विसर्गे शद्रुः इति रूपं भवति। रैट्। अग्रिममस्ति सद्रुः इति अस्ति। सद्रुः सद्रुः इत्युक्ते शदृ विशरणगत्यवसादनेषु इति धातु। कः धातुः अस्ति? विशरणगत्यवसादनेषु। किं धातु? शाद् इति वर्तते। दकारपूर्वति अकारः। कथं भवति तद्? इतः अन्वेषणीयं इत्येव। परन्तु शद इति करोति चेत् नायाति। शद इत्येव भवति। एवं करणीयं भवति। रैट्। ओके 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 ओके। पीडति शदृ विशरणगत्यवसादनेषु इति अस्ति। अस्तु। सद् इति भवति। सदृ सद्रु यथा विशीर्णस्वभाववान् इति भवति। सद्रुः सद्रु सद्रवः एवमेव। शदृ इत्यस्य स्थाने सदृ इति भवति। तर्हि शद्रु इति भवति। सृघस्यतः सृघस्यतः सृ खस् अद्
इति धातुत्रयम् तस्मात् अस्मिन्नेव अर्थे क्मरच् प्रत्ययः भवति क्मरच् प्रत्ययः विचित्र प्रत्ययः क्मरच् इति अस्ति क्मरच् मध्ये मर इति अवशिष्यते मरच् मध्ये चकारस्य हलन्त्यमिति लोपः भवति ककारस्यापि लोपः भवति लशक् वदन्ति तर्हि अवशिष्यते मर मर इति प्रत्ययः क्मरच् केभ्यः धातुभ्यः सृ घस् अद् एतेभ्यः धातुभ्यः तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु किं भवति मरच् प्रत्ययः भवति मरच् मरच् सूत्रार्थः स्पष्टः एतदस्ति सूत्रं सृघस्यतः क्मरच् इति अस्ति सृघस्यतः क्मरच् इति अस्ति सृघसि अद इत्येतेभ्यः धातुभ्यः तच्छीलादिषु कर्तृषु क्मरच् प्रत्ययः भवति इति सूत्रम् स्पष्टः अस्ति उदाहरणं पश्यामः सृ धातु सृ धातोः सृगतौ इति धातु सृगतौ इति धातोः तत्र किं भवति सृगतौ इति धातोः सृ इति धातोः यः गमनशीलः इत्यर्थे तत्र किं भवति गमनशीलः अस्ति इति कृत्वा सृ इति भवति कः प्रत्ययः क्मरच् अनुबन्धलोपे किं भवति मर इति भवति मिलित्वा श्रुमर इति भवति तस्मात् सुप्रत्ययरुत्वे विसर्गे श्रुमरः सृमरः इति अस्ति सृमरः राइट अग्रिमधातुः अस्ति खस् धातु खस्ल अदने इति धातु यस्य खादनं स्वभावः अस्ति सः किं खस्मरः खस्मरः सर्वदा खादति सः खस्ल पशु अदने इति अस्ति खसति खसति खसतः खसन्ति टू ईट खसति खसतः खसन्ति इति अस्ति वस्तुतः एतद् ओवर् ईट् इत्यर्थे अधिकप्रयोगः भवति अन्यथा खादति इत्येव प्रयोगः भवति यदा अधिकं खादति सः अस्ति खसति खस्मरः खस्मरः यदा तत्र एवं भवति खस खस धातु मरच् मरच् प्रत्ययः एवं मरच् प्रत्ययः तर्हि किं भवति मिलित्वा खस्मर खस्मर इति भवति तस्मात् सुप्रत्ययविसर्गे खस्मरः इति भवति अन्तिममस्ति तत्र कः शब्दः अद अदभक्षणे अदभक्षणे अद्मरः यः खान यदि खादति तस्य स्वभावः अस्ति तर्हि अद् अद् मर इति मरच् अद्मर सुप्रत्ययरुत्वे विसर्गे अद्मरः इति एतेन सह अद्यतनवर्गं वयम् अत्र समापयामः सर्वेभ्यः गुडी पडवा इत्यस्य शुभकामनाः चैत्र भवद्भ्यः अपि शुभाशयाः शान्तिमन्त्रेण अत्र अलङ्कुर्मः
सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखम्। ॐ शान्ति शान्ति शान्तिः।